समासप्रकरणम् अधीयानाः स्मः। समासप्रकरणे केवलसमासः अधीतः, अनन्तरं सुप्सुपासमासः अधीयमानः अस्ति। सुप्सुपासमासः समाप्तः, अव्ययीभावसमासः इदानीम् अधीयमानः अस्ति। तर्हि अव्ययीभावसमासः यः वर्तते तत्र किञ्चित् वैशिष्ट्यम् अस्ति। किं वैशिष्ट्यम् इति एकवारं पुनरावलोकनं कुर्मः। एकं तु अव्ययीभावसमासः अव्ययं भवति इति एकः विशेषः। कृष्णशब्दः अव्ययं नास्ति, किन्तु यदा तस्य समासः भवति अव्ययीभावसमासः उप इति अव्ययेन सह, तदानीम् उपकृष्णम् इति अव्ययं जायते। उपकृष्णम् इति शब्दः अव्ययं सम्पद्यते। तर्हि अव्ययीभावसमासस्य एकम् इदं वैशिष्ट्यम्। अतः केचित् नाम बहवः प्राचीनाः आचार्याः एवं वदन्ति स्म, अव्ययीभावसमास इति नाम किमर्थम् अस्ति, उपकृष्णम्, अतिनिद्रम्, दिशयो अपदिशम् इत्येतादृशाः ये शब्दाः सन्ति, एतेषाम् अव्ययीभावसमासः किमर्थम् इति चेत् प्राचीनाः आचार्याः एवं वदन्ति स्म। किम्? अनव्ययस्य अव्ययभावः अव्ययीभावः। अनव्ययम् अव्ययं भवति यस्मिन् समासे, सः अव्ययीभावः। That which is not अव्ययं becomes अव्ययम्। किम् अवगच्छन्ति? पुनरेकवारं वदतु महोदय। अनव्ययम् अव्ययं भवति। इति अव्ययीभावः इति प्राचीनाः वदन्ति स्म। तस्य कारणम् इदमेव। सूत्रं वा? सूत्रं न, सूत्रं नास्ति। अव्ययीभावः इति नाम किमर्थम् आगतम् अस्य समासस्य? What is the reason behind naming this samasa as avyayibhava? What is the reason? इदं कारणमस्ति। एवं प्राचीनाः वदन्ति स्म, अनव्ययम् अव्ययं भवति। यद् अव्ययं नास्ति तदपि अव्ययं भवति। कृष्णशब्दः नास्ति, किन्तु उपकृष्णम् अव्ययं न पश्यन्तु। अतिदिशं, दिशाशब्दः अव्ययं नास्ति, किन्तु समासः जातः अतिदिशम् इति, तस्य रूपाणि न भवन्ति। एकम् इदं वैशिष्ट्यं। द्वितीयं वैशिष्ट्यं, अव्ययीभावसमासः नपुंसकं स्यात्। सूत्रद्वयमस्ति खलु, अव्ययीभावश्च इति एकं सूत्रं प्रथमाध्यायस्य प्रथमपादे वर्तते। अन्यदेकम् अव्ययीभावश्च इति सूत्रं द्वितीयाध्यायस्य चतुर्थपादे। एकं सूत्रं तु वदति अव्ययीभावसमासः अव्ययं भवति इति एकं सूत्रं वदति। द्वितीयं सूत्रं वदति अव्ययीभावसमासः नपुंसकं स्यात् इति वदति। द्वितीयमिदं वैशिष्ट्यम् अव्ययीभावसमासस्य। भवतु, इदानीम् अव्ययीभावसमासविधायकानि बहूनि सूत्राणि सन्ति। तेषु बहुषु सूत्रेषु प्रधानं सूत्रम् इदमेव भवति। किम्? अव्ययं विभक्ति इत्यादि सूत्रं। समीचीनं सूत्रम् अस्ति इदम्। अत्र भवन्तः पश्यन्तु कीदृशाः प्रयोगाः आगच्छन्ति। अत्र भवन्तः एव अग्रे अग्रे पश्यन्तु कीदृशाः प्रयोगाः आगच्छन्ति इति। पश्यामः इदानीं वयं कुत्र पर्यन्तम् आगताः इदानीम् इति चेत् उपकृष्णम् इति पठितम्, अधिगोपम् इति पठितम्। तर्हि विभक्त्यर्थे
विद्यमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। एतद् विषये अस्माभिः पठितं। We have studied thorough this किम अव्ययं विभक्त्यर्थे वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। किम उदाहरणम् इति चेत् उदाहरणम् अधिहरि। अधिहरि इत्यत्र अधि इति यद् अव्ययं वर्तते तद् सप्तम्यर्थे वर्तते। तर्हि अधिहरि। द्वितीयम् उदाहरणं किम् उक्तम्? अधिगोपम्। अधिगोपम् इत्यस्य गोपी इति लौकिक विग्रहवाक्यं, गोपा ङी अधि इति अलौकिक विग्रहवाक्यं। समासः समासस्य प्रक्रिया पूर्वम् उक्ता मया, भवद्भिः ज्ञाता श्रुता च। इदानीम् अग्रे गच्छामः। इदानीं कश्चित् महानुभावः इदानीम् आगतः। मया पुनः पृष्ठे गन्तव्यम्। इदानीं पश्यन्तु। इदानीमेव कश्चित् प्रविष्टः। महानुभावः इति वा जी? इदानीं समीपार्थे विद्यमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। तद्विषये ज्ञातव्यमस्ति अस्माभिः। पुनः कश्चित् आगतः। पश्यन्ति, दृश्यते खलु? कृष्णस्य समीपं लौकिक विग्रहवाक्यम्। इदानीं किम् अध्येतव्यमस्ति अस्माभिः? समीपार्थे विद्यमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते इति अध्येतव्यमस्ति अस्माभिः। तर्हि कृष्णस्य समीपम् इति लौकिक विग्रहवाक्यम्। अलौकिक विग्रहवाक्यं कृष्णा ङस् उपा। कृष्णा ङस् उपा। समासः केन सूत्रेण? अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्था भावात्यया संप्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्य योगपद्य सादृश्य संपत्ति साकल्यान्त वचनेषु इति सूत्रम्। अनेन सूत्रेण समासः सुब्लुक् सुपो कृतद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञा, सुपो धातु प्रातिपदिको इति सूत्रेण सुब्लुक् सुब्लोपः इति लिखितं। टङ्ककस्य दोषः वर्तते। सुब्लुक् भवति, न तु लोपः भवति। तर्हि किं जातम् इदानीं? कृष्णा उपा इति जातम्। प्रथमा निर्दिष्टं समास उपसर्जनम् इति सूत्रेण उप इत्यस्य उपसर्जन संज्ञा। कथम् उप इत्यस्य उपसर्जन संज्ञा अस्ति? कश्चित् वदति वा भवत्सु? उप इत्यस्य उपसर्जन संज्ञा कथम् अस्ति? सूत्रं तु तत्र वर्तते,
किन्तु व्हाट इज द प्रोसेस? अव्ययम् किम प्रथमा निर्दिष्ट किम किम प्रथमा निर्दिष्टम प्रथमा निर्दिष्टम नाम समास विधायकं यद् शास्त्रं वर्तते, शास्त्रं नाम सूत्रं, तस्मिन् सूत्रे प्रथमान्ततया निर्दिष्टं वर्तते अव्ययम्। कृष्ण उप इत्यत्र अव्ययं वर्तते उप, अतः तस्य उपसर्जन संज्ञा। उपसर्जनं पूर्वं किं रूपं जातम्? उपकृष्ण इति रूपं जातम्। इदानीं प्रातिपदिकसंज्ञा अस्ति अस्य अव्ययी भावश्च इति सूत्रेण नपुंसकत्वम् अस्ति एव। तर्हि सु प्रत्ययः आगच्छति। सु प्रत्ययः आगच्छति। सु इत्यस्य स्थाने अम् इति आदेशः। तत् सूत्रम् अत्र न लिखितं, भवन्तः लेखितुम् इच्छन्ति चेत् लिखन्तु। सूत्रं वर्तते अतोम्। सूत्रं वर्तते अतोम्। अतोम् इति सूत्रम्। अतोम् इत्यस्य सूत्रस्य कः अर्थः इति चेत् अदन्तात् अङ्गात् परस्य सु इत्यस्य अम् स्यात्। पश्यन्तु, उपकृष्ण इति कीदृशम् अङ्गं वर्तते? अकारान्तम् अङ्गं वर्तते। भवन्तः चिन्तयेयुः, भोः अङ्गम् इत्युक्ते किं भवति इति चेत् सूत्रमेकं वर्तते। यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेङ्गम् इति एकं सूत्रं वर्तते। अनेन इदं सूत्रं किं वदति इति चेत् यस्मात् यः प्रत्ययः विधीयते। सु इति प्रत्ययः कस्मात् विहितः भोः वदन्तु? सु इति प्रत्ययः कस्मात् विहितः? उपकृष्ण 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 इति प्रातिपदिकात् सु इति प्रत्ययः विहितः। तर्हि यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेङ्गम् इति सूत्रं किं वदति इति चेत् यस्मात् यः प्रत्ययः विहितः, उपकृष्ण इत्यस्मात् सु इति प्रत्ययः विहितः, तर्हि तस्मिन् प्रत्यये परे सु इति प्रत्यये परे पूर्वस्य अंगसंज्ञा। तर्हि उपकृष्ण इत्यस्य अंगसंज्ञा जाता। इदानीं भवन्तः इदं सर्वं न चिन्तयन्तु। अङ्गम् इत्युक्ते किम्? अङ्गम् इत्युक्ते बाडी पार्ट वा? तत् सर्वं न चिन्तनीयम्। दिस् इज आर्टिफिशियल इंटेलिजेंस। हियर द नेम्स आर केप्ट आर्टिफिशियली। अतः तर्हि अङ्गम् इत्युक्ते तद् यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेङ्गम्। यस्मात् यः प्रत्ययः विहितः, उपकृष्ण इत्यस्मात् सु प्रत्ययः विहितः। तस्मिन् प्रत्यये परे, प्रकृते सु प्रत्यये परे पूर्वस्य उपकृष्ण इत्यस्य अंगसंज्ञा भविष्यति। अतोम् इति सूत्रस्य कः अर्थः उक्तः मया? अकारान्तात् अङ्गात् परस्य, अङ्गात् परस्य नाम अंगसंज्ञकात् परस्य सु इत्यस्य स्थाने अम् इति आदेशः स्यात्। कीदृशात् अकारान्तात् अङ्गात् इति चेत् नपुंसकात्। भोः ध्यानेन शृण्वन्तु किमहं वदामि। नाम अत्र एकं सूत्रं कश्चित् वर्तते, अस्मदीयः छात्रः, तेन टङ्कनं कृतम्। एकं सूत्रं टङ्कनं कृतं नाम मया कारितं। तर्हि अत्र एकं सूत्रं त्यक्तं। किं सूत्रम्? अतोम् इति सूत्रं त्यक्तम्। अतोम् इति सूत्रं किं वदति? अकारान्तात् नपुंसकात् अङ्गात् परस्य सु इत्यस्य स्थाने अमादेशः स्यात्। तर्हि इदानीं भवद्भिः अवगतम् अव्ययी भावश्च इति सूत्रेण अव्ययी भाव समासस्य नपुंसक संज्ञा किमर्थं कृता इति अवगतं भवद्भिः? महोदय। नाम पश्यन्तु, अस्माभिः अव्ययी भावश्च इति सूत्रद्वयमस्ति, जानन्ति खलु?
अहं पुनः पुनः स्मारयामि इदम् एकम् अव्ययीभावश्च इति सूत्रं किं वदति इति चेत् अव्ययीभावसमासः अव्ययं स्यात् इति वदति। तद्विषये नास्ति शङ्का, तद्विषये वयं चर्चाम् इदानीं न कुर्मः। वयं द्वितीयं यत् सूत्रमस्ति अव्ययीभावश्च तस्य विषये चर्चां कुर्मः। किं वदति तत् सूत्रम् इति चेत् अयं नपुंसकं स्यात्। अयं नाम अयम् अव्ययीभावसमासः नपुंसकं स्यात्। तर्हि उपकृष्णा इत्यस्य नपुंसकत्वम् आगतम्। किमर्थम्? अस्य किं प्रयोजनम् अस्ति भोः? इदमेव प्रयोजनं। किम्? उपकृष्णा अस्मात् सु प्रत्ययः विहितः अस्माभिः। अतोम् अकारान्तात् नपुंसकात् अंगात् परस्य सु इत्यस्य अम् आदेशः स्यात्। तर्हि सु इत्यस्य स्थाने अम् इति आदेशः आगतः। उपकृष्णा अम्। अमि पूर्वः। अमि परे पूर्वरूपमेकादेशः स्यात्। उपकृष्ण इत्यत्र नकारोत्तरवर्ती यः आकारः एवं अम् इत्यत्र यः आकारः, उभयोः अकारयोः स्थाने पूर्वरूपमेकादेशः। पूर्वरूपमेकादेशः नाम द्वयोः वर्णयोः स्थाने पूर्वं विद्यमानः यः वर्णः सः एकः वर्णः द्वयोः स्थाने भविष्यति। अवगतम्? भोः अवगतम्? आम् आचार्य। आम्। रमेशः इति अस्ति। रमा प्लस ईशः। कः सन्धिः वर्तते अत्र? रमेशः। गुणसन्धिः। केन सूत्रेण? अधोगुण। आदुगुणः। आद्गुणः। सूत्रस्य कः अर्थः? सूत्रार्थम् अहं वदामि, शृण्वन्तु। अवर्णात् किं भोः? अवर्णात् परस्य अच् वर्णे परे पूर्वपरयोः एकः एव गुणः आदेशः भवति। भवतु वा? सम्यक् उक्तं। सम्यक् उक्तं नाम प्रयासः सम्यक् कृतः, किन्तु कौमुद्यां पङ्क्तिः कथम् अस्ति इति अहं वदामि। अवर्णादचि पूर्वपरयोः गुणैकादेशः स्यात्। अवर्णादचि परे रमा, रमा इत्यत्र आकारः अवर्णः। ईशः, ईशः इत्यत्र ईकारः अच् वर्तते। तर्हि अवर्णात् अचि परे पूर्वपरयोः, पूर्वपरयोः नाम रमा इत्यत्र यः आकारः, ईशः इत्यत्र यः ईकारः, द्वयोः स्थाने एकः आगच्छति। द्वौ निवर्तेते, द्वयोः स्थाने एकः आगच्छति। अवगतम्? अमि पूर्वः, अमि परे पूर्वरूपम् एकादेशः स्यात्। एकादेशः इत्यस्य को अर्थः? उपकृष्णा इत्यत्र नकारोत्तरवर्ती यः अकारः एवं अम् इत्यत्र यः अकारः, द्वौ अकारौ गच्छतः, तयोः द्वयोः स्थाने पूर्वं विद्यमानः यः वर्णः कः वर्तते? अकारः, सः भवति एकादेशः। एकादेशः नाम द्वयोः स्थाने एकः आदेशः। द्वौ गच्छतः, द्वयोः स्थाने एकः आगच्छति। किम् अद्य रहस्यं ज्ञातम् एकादेशः इत्यस्य? तर्हि इदानीम् उपकृष्णम् इत्यत्रापि एवमेव जातम्। तर्हि इदं विचित्रं पश्यन्तु। अव्ययीभावसमासः अव्ययं भवति, किन्तु अव्ययीभावसमासः नपुंसकलिङ्गमपि भवति। इदमपि वैशिष्ट्यमस्ति। अन्येषाम् अव्ययानाम् अव्ययीभावसमासस्य अव्ययस्य च अयं भेदः, महान् भेदः। दिस् इज द डिफरेंस बिटवीन कॉमन अव्ययास and अव्ययीभावसमास अव्ययास। किम्
कः सः भेदः इति चेत् अन्यानि यानि अव्ययानि तेषां लिंगं वचनं विभक्तिः कापि न भवति, किन्तु अव्ययीभावसमासस्य वचनं न भवति, विभक्तिः न भवति, किन्तु लिंगं भवति। किम् अवगतम्? अयं विशेषः अस्ति। इदानीम् महोदय, उदाहरणं वदामि। అవ్యయీ భావ సమాసం బట్టి అవ్యయం అవుతుంది. అది అవ్యయం అయ్యాక ఇంకా అవ్యయం అయ్యాక అవ్యయం రూల్స్ అన్ని ఫాలో అయ్యి ఇంకా లింగం వచనం కూడా ఉండవు కదా అప్పుడు. కాదు, దీనికి మినహాయింపు ఉంది కదా, నేను అదే చెప్తున్నాను కదా ఇప్పుడు. అంటే అవ్యయీభావ సమాసం పూర్తిగా అవ్యయం అవ్వదు. అవ్యయ భావ సమాసం నుంచి వచ్చిన అవ్యయం పూర్తిగా అవ్యయం అవ్వదంటే అవ్యయం అవుతుంది అని చూస్తున్నాం కదా, ఒక్క విషయం తప్ప. ఆ ఒక్క విషయంలో అది ఉందన్నమాట. ఎందుకంటే దీనికి లింగం ఎందుకు తెస్తున్నారంటే కొన్ని కార్యాలు చేయాల్సి ఉన్నాయి. ఆ కార్యాలు ఎప్పుడు జరుగుతాయంటే అవ్యయీభావ సమాసానికి మనము ఈ సమాసాన్ని నపుంసకలింగంగా మారుస్తేనే ఆ కార్యాలు జరుగుతాయి. ఓకే ఓకే, ధన్యవాదాలు. So it will be always be only napumsakalinga. इदानीं कः प्रश्नः अस्ति तस्याः? समीचीनः प्रश्नः। भवतां मनस्वपि अयं प्रश्नः आगच्छेत् कदाचित्। सा पृच्छति, अव्ययीभावसमासः अव्ययं भवति तर्हि तस्य नपुंसकलिङ्गत्वं किमर्थम् उच्यते? मया तदेव उच्यते स्म। तया मध्ये प्रश्नः कृतः, अहम् इदमेव वक्तुम् इच्छामि स्म। किम्? अव्ययीभावसमासः अपि अव्ययम् अस्ति, अव्ययीभावश्च इति सूत्रेण, किन्तु द्वितीयं यद् अव्ययीभावश्च इति सूत्रम् अस्ति तत् सूत्रं वदति, भोः सत्यम्, अव्ययीभावसमासः अव्ययमस्ति सत्यं, किन्तु अव्ययीभावसमासः नपुंसकमपि स्यात् इति तद्वदति। किमर्थं भोः? अव्ययीभावसमासः अव्ययं भवति इत्युक्ते तस्य लिङ्गमपि न स्यात्। अव्ययम् इत्युक्ते यस्य लिङ्गं वचनं विभक्तिः सर्वमपि समानं भवति, किन्तु अत्र किम् अस्ति? नपुंसकलिङ्गत्वं कथम् उच्यते इति चेत् अव्ययीभावसमासस्य नपुंसकलिङ्गत्वम् उच्यते चेत् तस्य नपुंसकलिङ्गत्वम् आश्रित्य कतिचित् कार्याणि करणीयानि सन्ति। यथा प्रकृते अस्माभिः सु इत्यस्य स्थाने अम् इति आदेशः कृतः। अयम् आदेशः तदानीमेव सिद्ध्यति यदा अव्ययीभावसमासस्य नपुंसकत्वं स्यात्। किमर्थम् इति भवन्तः पृच्छेयुः। इति चेत् अतोम् इति यत् सूत्रमस्ति तत् किं वदति? अकारान्तात् नपुंसकात् अङ्गात् परस्य सु इत्यस्य अमादेशः स्यात् इति वदति। तर्हि कदा कर्तुं शक्यते? अकारान्तात् परस्य सु इत्यस्य अमादेशः कदा कर्तुं शक्यते? यदा अकारान्तम् अङ्गं नपुंसकलिङ्गं स्यात्, तदानीमेव कर्तुं शक्यते। Otherwise the formula atom will not work, because this is artificial intelligence. The formula is applied in those circumstances only when all the circumstances are matched, then only the formula is applied. మహోదయ, అవగతం? ఇంకో క్వశ్చన్. ఇప్పుడు అవ్యయీభావ సమాసంతో వచ్చింది ప్రతిదీ నపుంసకమే అవుతుందా? అది వికల్పేనా లేకపోతే నిత్యమా? వికల్పేన నాస్తి, నిత్యమేవ అవ్యయీభావ సమాసస్య నపుంసకలింగత్వం భవతి. ఓకే, ఇన్ దట్ కేస్ దెన్ ఒక అవ్యయం తీసుకుంటే అది సమాసం నుంచి అవ్యయీభావ సమాసం నుంచి వచ్చిందా లేకపోతే మామూలుగా జస్ట్ ధాతు ఆ వర్డే అవ్యయమా అని అనుకొని అప్పుడు వర్డే అవ్యయం అయితే ఏముండదు, లింగం ఉండదు. సమాసం నుంచి వస్తే కనుక అవ్యయము ఆ లింగం ఉంటుంది. ఓకే, అట్లా ఉంటా. కరెక్టేనా నా అండర్స్టాండింగ్? नाम अव्ययीभाव समासात् अव्ययं यदि जातं तर्हि तदव्ययं नपुंसकलिङ्गं भवति। किन्तु तस्य पुनः अन्यासु विभक्तिषु अन्येषु वचनेषु रूपाणि न भवन्ति। इदमपि बुद्धौ स्थापनीयम्। कदाचित् तृतीयायाम् एवं सप्तम्यां रूपाणि स्युः। तृतीया सप्तम्योर्बहुलम् इति पठितं खलु?
किन्तु अन्येषु वचनेषु कदाचित् नाम बहुलम् इति किमर्थम् उक्तं चेत् यत्र यत्र दृश्यते तथा प्रयोगः तत्र अन्यत्र सर्वत्रापि अव्ययी भाव समासः अव्ययं भवति, किन्तु इदं विशिष्टम् अव्ययं वर्तते यस्य लिंगं वर्तते। सर फिर आदिहरि में नपुंसक लिंग नहीं है ना सर? अधिहरि में भी है, किंतु उसके नपुंसक लिंग होने न होने से व्याकरण की रीति से कोई लाभ नहीं होने वाला है, किंतु उपकृष्णम में होने वाला है। उपकृष्णम में क्या होने वाला है? सु के स्थान पर अम आदेश होगा, वो तभी होगा जब नपुंसक लिंग हो उपकृष्ण शब्द। अवगतम? हाँ हाँ सर। इदानीं भवतः प्रश्नस्य समाधानम् अहम् एवं वदामि, समुद्रे वृष्टिः भवति वा न वा? कः लाभः अस्ति? अवगतम्? प्रश्नः कः अस्ति? पर्जन्यवदिह लक्षण प्रवृत्तिः। पश्यन्तु, लक्षणं लक्षणं नाम सूत्रं, सूत्रस्य प्रवृत्तिः कथं भवति, अप्लिकेशन् कथं भवति सूत्रस्य, प्रवृत्तिः नाम अप्लिकेशन् कथं भवति इति चेत् पर्जन्यवत्। पर्जन्यः यः वर्तते मेघः, सः इदं न पश्यति कुत्र जलम् अस्ति कुत्र भूमिः अस्ति इति, यत्र कुत्रापि वर्षति। इदानीम् अधिहरि इत्यत्र आवश्यकता नास्ति इति कृत्वा नपुंसकलिङ्गत्वं न भविष्यति इति नास्ति। अधिहरि इत्यत्र नपुंसकलिङ्गत्वस्य किमपि प्रयोजनं नास्ति इति कृत्वा उपकृष्णम् इत्यत्र नपुंसकत्वं न भविष्यति इति नास्ति। अवगतम्? आम् सर। भवतु। अयं महानुभावः अन्यः कश्चित् आगच्छति पुनः पुनः। हाँ, तर्हि भोः इदानीम् अतोम् इति सूत्रविषये चर्चा आरब्धा, बहु दूरपर्यन्तं गता। कुत्रापि क्लेशः अनुभूतः वा भवद्भिः, काठिन्यम् अनुभूतं वा? नास्ति। अग्रे गच्छामः, अग्रे गच्छामः। अमी पूर्वः इति सूत्रेण पूर्वरूपम्, उपकृष्णम् इति रूपम्। तर्हि इदानीं किं किम् आगतं? विभक्त्यर्थे उदाहरणं वर्तते अधिहरि अधिगोपम्, समीपार्थे उदाहरणं वर्तते अव्ययीभाव समासस्य उपकृष्णम्, अव्ययं विभक्ति समीप समृद्धिः। समृद्धिः इत्यस्मिन् अर्थे विद्यमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। पश्यन्तु, उदाहरणं पश्यन्तु। मद्राणां समृद्धिः, मद्राणां समृद्धिः। मद्राणां मीनिंग अर्थं कः? मद्राणाम् इत्युक्ते मद्रदेशस्य इत्यर्थः। मद्रदेशः इत्युक्ते माद्री न, मद्रदेशः इत्युक्ते ईरान्। ईरान् देशः अस्ति खलु साम्प्रतं, तस्य प्राचीनकाले नाम आसीत् मद्रदेशः इति। किन्तु ईरान् जनाः स्वयं न जानीयुः कदाचित्, किन्तु वयं जानीमः। किन्तु अस्माकं ज्ञानेन कः लाभः? वयं दुर्बलाः खलु। इदानीं प्रपञ्चे यः शक्तिशाली भवति तस्यैव सत्यं सर्वे स्वीकुर्वन्ति। भवतु, ते सर्वेपि इदानीं कथं जाताः? भवतु।
मद्रदेशः मद्रदेशः बहु समृद्धः आसीत् पूर्वं प्राचीनकालात् एव तत्रत्या एव माद्री एतेषां मातुलः पाण्डवानां मातुलः शल्यः मद्रदेशस्य एव आसीत् नकुलसहदेवस्य माता मातुलः माता माद्री आम् भवतु। तर्हि इदानीं मद्राणां समृद्धिः सुमद्रं देशवाचकाः शब्दाः प्रायः बहुवचने भवन्ति एवं लोके व्यवहारः आसीत्। अङ्गाः भङ्गाः अङ्गाः अर्थं कः महोदय? अर्थं कः? मद्रदेशः नाम अर्थं कः? अर्थः कः भवति भोः मद्रदेशस्य? इदानीं देशानाम् अर्थः वक्तुं न रूढानि भवन्ति तानि नामानि। ओके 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 एवं भवति भवतु। किन्तु ते बलिष्ठाः भवन्ति स्म मद्राः बलिष्ठाः फिजिकली वेरी फिट तथा आसन् ते सर्वेपि भवतु। महाभारतयुद्धे सर्वेपि आगताः भूमण्डले यावन्तः राजानः सर्वेपि आगताः महाभारतयुद्धे। किमर्थम् इति चेत् युधिष्ठिरः चक्रवर्ती राजा आसीत्। तर्हि चक्रवर्ती राजा युद्धं करोति चेत् सर्वैः आगन्तव्यं तेन सह वा तद्विरोधे वा सर्वैः आगन्तव्यम्। अस्तु भवतु। तर्हि मद्रशब्दः बहुवचने देशवाचकाः शब्दाः प्रायः बहुवचने भवन्ति। अङ्गाः बङ्गाः कलिङ्गाः उशीनराः बाहीकाः आन्ध्राः चौलाः पौण्ड्राः इति सर्वेपि बहुवचने मद्राः बहुवचने भवन्ति। पाञ्चालाः। तर्हि मद्राणां समृद्धिः अत्र मद्राणाम् इत्युक्ते एकस्यैव देशस्य नाम बहुवचने प्रयुज्यते। देशवाचकाः शब्दाः तथा भवन्ति बहुवचनान्ताः किन्तु तेन एकः एव पदार्थः उच्यते न तु बहवः। एकः एव देशः उच्यते न तु बहवः। तथा व्यवहारः आसीत् लोके तस्मिन् समये। मद्राणां यदि मद्रा राज्यस्य जनाः न तत्सर्वं न जनाः न जनाः अत्र समृद्धिः तिष्ठति फर्टिलिटी तिष्ठति। तर्हि देशस्य विषये उच्यते न तु प्रत्येकं जनस्य विषये नोच्यते तत्र। सु प्रत्यय अस्ति वा? मद्रा आम् सु न सु इति अव्ययं समृद्धिः इत्यस्मिन् अर्थे विद्यमानम् अव्ययम्। मद्राणां समृद्धिः इति लौकिकविग्रहवाक्यं मद्रा आम् सु इति अलौकिकविग्रहवाक्यं अव्ययं विभक्ति इत्यादि सूत्रेण समृद्ध्यर्थे विद्यमानं सु इति अव्ययं मद्रा आम् इति समर्थेन सुबन्तेन सह समस्यते स च अव्ययी भावः। सुपो धातु प्रातिपदिक कृत्तद्धित समासाश्च इति प्रातिपदिक संज्ञा सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुब्लुक् सु इत्यस्य उपसर्जन संज्ञा प्रथमा निर्दिष्टं समास उपसर्जनं पूर्वं सुमद्रा सु प्रत्ययः आगच्छति पूर्ववत्। अव्ययी भावश्च इति सूत्रेण नपुंसकत्वम् अस्ति एव। सु इत्यस्य स्थाने अम् इति आदेशः। अमि पूर्वः इति पूर्वरूपम्। नाव्ययी भावाद् अतों त्वपञ्चम्याः अमादेशः सु इत्यस्य स्थाने अमि पूर्वः इति पूर्वरूपम् सुमद्रम् इति रूपं जातम्। अग्रे गच्छामः। अत्र कोऽपि प्रश्नः नास्ति खलु? अग्रे गच्छामः। यवनानां वृद्धिः अव्ययं विभक्ति समीप समृद्धि वृद्धि वृद्धिः नाम
विगतारिद्धिः वृद्धिः। विगतारिद्धिः इत्यस्य को अर्थः दारिद्र्यम् इत्यर्थः। दारिद्र्यम् इत्यर्थः। रिद्धेः अभावः। विगतारिद्धिः वृद्धिः। विगता नाम नष्टा इत्यर्थः। विगतारिद्धिः वृद्धिः। यवनानां वृद्धिः दुर्यवनम्। यवना आम दुर् इति अव्ययम् वृद्धि इत्यस्मिन् अर्थे वर्तते, तस्य समासः। सुपो धातु प्रातिपदिक सुब्लुक्। दुर् इत्यस्य उपसर्जन संज्ञा उपसर्जनं पूर्वम् अनन्तरं रूपं पूर्ववत्। दुर्यवनम्। यवनदेशः जानन्ति? यवनदेशं ग्रीस। ग्रीक देशः। ते इदानीमपि दरिद्राः एव। कथम् इति चेत् यूरोपियन् यूनियन् अस्ति खलु? यूरोपियन् यूनियन् तः ऋणं स्वीकृत्य जीवन्ति ते इदानीमपि। यदा यूरोपियन् यूनियन् वदति वयं धनं दातुं न इच्छामः, सर्वेपि मार्गान् अवरुन्धन्ति आगत्य। जाम् रोड जाम् कुर्वन्ति आगत्य। न ऋणं यच्छन्तु अस्मभ्यम् इति। तो एवं तेषां दुर्दशा अस्ति इदानीं। तत्रत्यः एव आसीत् अलेक्साण्डर् यवनदेशस्य। भवतु। तर्हि इदानीं यवनानां वृद्धिः दुर्यवनम्। नास्तिकानां दर्शनं वर्तते। दर्शनं नाम फिलासफी। किं? यावत् जीवेत् सुखं जीवेत् ऋणं कृत्वा घृतं पिबेत् भस्मीभूतस्य देहस्य पुनरागमनं कुतः? चार्वाक। हाँ, चार्वाक मतम। किम? जब तक जीना है आनंद से जियो। तो कैसे आनंद से जिएंगे? ऋणम स्वीकुर्वन्तु, लोन। तो लोन कैसे चुकाएंगे? चुकाना ही नहीं है लोन। क्यों? हम लोन के पैसे से आनंद मनाते हुए ही समाप्त हो जाएंगे। तो शरीर को तो कोई वापस ला नहीं सकता है। अतः यवनाः इदानीं ये सन्ति ग्रीक देशस्य जनाः, ते यूरोपीय देशानां दयया जीविताः सन्ति, कृपया जीविताः सन्ति, अनुग्रहेण जीविताः सन्ति। एवं दुरवस्था अस्ति इदानीं। संपूर्ण पाश्चात्य देशाः सर्वे एवं सन्ति। धनं धनं प्रतिदिनं धनस्य विषये चिन्तयन्ति। भवतु। ऋणं स्वीकृत्य तेषां मतं किम् अस्ति चेत् खावो पीवो मजा करो। हाँ, तदेव तदेव। भवतु, अग्रे गच्छामः। दुर्यवनम् इति जातम्। महोदय, प्रश्नः अत्र समादेशः नाभिभाव अतो पंचम्याः इति सूत्रं प्रसक्तिः अस्ति। पूर्वं दृष्टवन्तः उपकृष्णं, तत्र किमर्थं अतोऽम् इति? अस्तु, समीचीनः विषयः उत्थापितः भवद्भिः। किं नाम न दृश्यते भवतः अत्र? श्रीनिवासन्। समीचीनः प्रश्नः भोः। मम मनसि अपि अयं विषयः इदानीमेव स्फुरितः। एतद् विषये एवं कुर्मः। नपुंसकत्वस्य अन्यानि प्रयोजनानि सन्ति। तानि कानि प्रयोजनानि इति अग्रे आगमिष्यन्ति। तर्हि अत्र अमादेशः नाव्ययी भावादिति सूत्रेणैव भवतु। अतोम् इति सूत्रं मास्तु। तत् सूत्रम् अग्रे अहं पुनः वदिष्यामि कुत्र आगमिष्यति तत् सूत्रम् इति। समीचीनः प्रश्नः। जागरूकाः, भवन्तः जागरूकाः सन्ति इति ज्ञायते अनेन। यू आर ऑल अलर्ट। ओके, बहुत समीचीनम्। मक्षिकाणाम् अभावः। मक्षिकाणाम् अभावः
पश्यन्तु अव्ययीभावसमासः पूर्वपदार्थप्रधानः तर्हि मक्षिकाणाम् अभावः निर्मक्षिकम् निर्मक्षिकम् इत्यस्य अर्थः मक्षिकाणाम् अभावः यस्मिन् स्थाने अस्ति तस्य स्थानस्य निर्देशः न क्रियते निर्मक्षिकम् इत्यनेन मक्षिकाणाम् अभावमात्रं निर्दिश्यते मक्षिकाणाम् अभावमात्रं निर्दिश्यते निर्मक्षिकम् इत्यत्र पूर्वपदं वर्तते निर् उत्तरपदं वर्तते मक्षिकम् तर्हि पूर्वपदार्थ प्रधानः अव्ययीभावः खलु तर्हि निर् इत्यस्य अर्थः वर्तते अभावः केषाम् अभावः इति चेत् मक्षिकाणाम् तर्हि इदानीं निर्मक्षिकम् इत्यस्य अर्थः वर्तते मक्षिकाणाम् अभावः मक्षिकाणाम् अभावमात्रं विवक्षितम् अत्र न तु तत् स्थानं यस्मिन् स्थाने मक्षिकाः न सन्ति इदं बुद्धौ स्थापयन्तु अवगतम् भवतु तर्हि अत्र प्रक्रिया अपि पूर्व तत्रापि कस्मिन् अर्थे अयं समासः भवति इति चेत् अर्थाभावः अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्थाभाव अर्थस्य अर्थः नाम समथिंग प्रकृते कः अर्थः वर्तते मक्षिकाः अर्थाः सन्ति मस्किटोस् आर् द थिंग्स हियर तर्हि तेषां तासाम् अभावः मक्षिकाणाम् अभावः निर्मक्षिकम् निर्मक्षिकमस्ति निर्मक्षिकमस्ति इत्यस्य कः अर्थः मक्षिकाणाम् अभावः अस्ति निर्मक्षिकं नास्ति निर्मक्षिकं नास्ति नाम मक्षिकाणाम् अभावः नास्ति इत्यर्थः मक्षिका इत्यस्यैव अपभ्रंशः मस्किटो एवं किमपि जातं स्यात् शब्दस्य अपभ्रंशः केन रूपेण भवति इत्यत्र नियमः कोऽपि नास्ति येन केनापि रूपेण भवति भवतु तर्हि अत्र प्रक्रिया कथम् अस्ति पश्यन्तु मक्षिकाणाम् अभावः लौकिक विग्रहवाक्यं मक्षिकाणाम् अभावः मक्षिका आम् निर् निर्रिति अव्ययम् अभावार्थे वर्तते अभावः एब्सेंस तस्मिन् अर्थे वर्तते तर्हि मक्षिका आम् निर् अव्ययं विभक्ति इत्यादि सूत्रेण समासः कृत्तद्धित समासश्च सुपो धातु प्राद्वय सुब्लुक् प्रथमानिर्दिष्टं समास उपसर्जनम् उपसर्जनं पूर्वं निर्मक्षिका इदानीं निर्मक्षिका इत्यत्र कथंचित् विग्रहः कर्तुं शक्यते खलु मक्षिकाणाम् अभावः मक्षिकाणाम् अभावं मक्षिकाणाम् अभावेन मक्षिकाणाम् अभावाय मक्षिकाणाम् अभावात् मक्षिकाणाम् अभावस्य मक्षिकाणाम् अभावे तर्हि मक्षिका इत्यस्यापि उपसर्जनसंज्ञा किन्तु एकविभक्ति चापूर्वनिपाते इति सूत्रेण तर्हि मक्षिका इत्यत्र इदानीम् उपसर्जनसंज्ञा जाता पुनः केन सूत्रेण एकविभक्ति चापूर्वनिपाते इति सूत्रेण कः लाभः तस्य गोस्त्रियोरुपसर्जनस्य उपसर्जनं यो गोशब्दः स्त्री प्रत्ययान्तं च तस्य का संज्ञा विधीयते तस्य किं विधीयते ह्रस्वः विधीयते तर्हि मक्षिका इत्यत्र स्त्री प्रत्ययः वर्तते टाप् प्रत्ययः तस्य इदानीं ह्रस्वः भविष्यति किं रूपं जातं निर्मक्षिका इति रूपं जातम् इदानीम् अव्ययी भावश्च इति सूत्रेण नपुंसकत्वम् आगच्छति अव्ययादाप्सुपः इति सूत्रेण सुब् लुक् प्राप्तः सु इत्यस्य लुक्
लुकं प्रबाध्य नाव्ययी भावाद् अतों त्वपञ्चम्याः इति सूत्रेण सु इत्यस्य लुकं प्रबाध्य अमादेशः, अमि पूर्वः इति सूत्रेण पूर्वरूपं निर्मक्षिकम् इति रूपं जातम्। इदानीम् अग्रे गच्छामः। कोऽपि प्रश्नः नास्ति खलु अत्र? अनन्तरं अव्ययं किं निर्विघ्नम् इत्यत्रापि विघ्नानाम् अभावः निर्विघ्नम्। अवगतम्? विघ्नानाम् अभावः निर्विघ्नम्। समीचीनः समीचीनः दृष्टान्तः उक्तः, समीचीनम् उदाहरणम् उक्तम्। महोदय, निर्मक्षिका is following the same pattern as Upakrishna. Everything, all the, is there any difference? I'm not seeing any difference. उपकृष्ण इत्यपेक्षया अपदिशम् इतिवत् वक्तुं शक्यते वा? यतोहि उपकृष्णम् इत्यत्र एकविभक्ति च पूर्वनिपाते गोस्त्रीयोर् उपसर्जनस्य इति किमपि नास्ति खलु? तद्वत् वक्तुं शक्यते। तथा चिन्तयतु, तथा चिन्तयतु। अपदिशम् इतिवत् वर्तते। तर्हि इदानीं समीचीनम् उदाहरणम् आगतम्। अतिनिद्रम्। अतिनिद्रम् इति शब्दं दृष्ट्वा अवैयाकरणः भ्राम्येत्। यस्तु अवैयाकरणः, the person who is not the grammarian, he may be confused by this word. Which word? Atinidram. Atinidram इत्यस्य सः कम् अर्थं चिन्तयेत्? अत्यधिका निद्रा इति चिन्तयेत्। किन्तु अतिनिद्रम् इत्यस्य अर्थः वर्तते निद्रा सम्प्रति न युज्यते। Sleeping is not good now. कस्मिन् अर्थे समासः अस्ति? असम्प्रति अर्थे। भोः, असम्प्रति इत्यस्मिन् अर्थे। अतिहिमम् इत्यपि अस्ति खलु पूर्वं? तद् मध्ये त्यक्तं। भवतु, पश्यामः। अतिहिमम् इति मध्ये अस्ति, तद् गतं, पश्यामः। हिमस्य अत्ययः। हिमस्य अत्ययः। अत्ययः नाम ध्वंसः, नाशः। वैनिशिंग, नाशः। वैनिश, वैनिश इति शब्दः अपि संस्कृतस्य विनाश इति शब्दात् वैनिश इति शब्दः आगतः। किं भोः? विनाश, वैनिश। अवगतम्? वैनिश and नाशक मध्ये वैनिश विनाश साम्यम् अस्ति? भवतु भवतु, Same phonetics. भवतु, आगच्छामः। तर्हि हिमस्य अत्ययः। अत्ययः इत्युक्ते ध्वंसः, नाशः, विनाशः। तर्हि अत्ययः इत्यस्मिन् अर्थे वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। हिमस्य अत्ययः, the melting of glaciers इति वक्तुं शक्यते अस्माभिः। अद्यत्वे विश्वस्य समस्या अतिहिमं वर्तते। अद्यत्वे विश्वस्य समस्या अतिहिमं वर्तते। हिमस्य अत्ययः इति वर्तते समस्या। तर्हि हिमस्य अत्ययः इति लौकिक विग्रहवाक्यं, हिमाङस् अति इति अलौकिक विग्रहवाक्यम्। अत्ययार्थे वर्तमानम् अव्ययं समस्यते। समासः सुब्लुक्, प्रक्रिया पूर्ववत् वर्तते। इदानीम् अग्रे गच्छामः। अतिनिद्रम् इत्यत्र निद्रा सम्प्रति न युज्यते।
अव्ययम विभक्ति समीप समृद्धि वृद्ध्यर्था भावात्यया संप्रति असंप्रति पश्यन्तु असंप्रति इत्यस्मिन् अर्थे वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। तर्हि अति इति यद् अव्ययम् अस्ति इदम् अव्ययम् असंप्रति इत्यस्मिन् अर्थे वर्तते। निद्रा इत्यनेन सह समासः। निद्रा सु अति अतिनिद्रम न योग्य काले नाम अयोग्य काले निद्रा यदि क्रियते चेत् तदानीम् अतिनिद्रम् इत्युच्यते। प्रक्रियां पश्यन्तु, प्रक्रिया पूर्ववत् वर्तते। अत्र अपदिशम् इतिवत् वर्तते प्रक्रिया सर्वात्मना। अग्रे गच्छामः अथवा कोऽपि प्रश्नः अस्ति अत्र? नास्ति, अग्रे गच्छामः। महोदय एकः प्रश्नः महोदय, अत्र यथा वयं ह्रस्वं कुर्मः पूर्वमपि अत्र किं ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रम् अत्र प्रयोगं कर्तुं शक्यते वा? न न, किमर्थम् इति चेत् निद्रा शब्दः स्त्रीलिङ्गे अस्ति खलु। परन्तु अत्र अव्ययीभावश्च इति अपि सूत्रं वर्तते खलु, तस्य नपुंसकलिङ्ग संज्ञा तस्मात् अनन्तरं शक्यते वा? न न न, तदर्थम् इदानीं ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यस्य अन्यत्र प्रयोजनं वर्तते। ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यस्य अन्यत्र प्रयोजनं वर्तते। अतिनिद्रम् इत्यादिषु गोस्त्रियोः उपसर्जनस्य सूत्रेणैव भवति। इदं सूत्रं पुनः यथा वयं स्त्रीलिङ्गे स्वीकृत्य गोत्र्याम् इति सूत्रं प्रयोगं कुर्मः, पुनः किम् अव्ययीभावः नपुंसकलिङ्गसंज्ञा नाम तत्र न तस्य अन्यानि प्रयोजनानि अग्रे आगमिष्यन्ति। नपुंसकलिङ्गत्वं यत् कृतं तस्य अन्यानि प्रयोजनानि अग्रे आगमिष्यन्ति। नाम भवती किं पृच्छति इति चेत् ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेणैव कर्तुं शक्यते खलु इति भवती पृच्छति। किन्तु तत्र पुनः परिभाषेन्दुशेखरादि ग्रन्थान् प्रति गन्तव्यम् अस्माभिः। इदं जानातु भवती, स्त्री प्रत्ययान्ताः ये शब्दाः, एवं गो शब्दः अन्ते अस्ति चेत् तत्र अनेनैव सूत्रेण भविष्यति। गोस्त्रियोरुपसर्जनस्य सूत्रेणैव भविष्यति। गोस्त्रियोरुपसर्जनस्य सूत्रेणैव भविष्यति। भवतु, अग्रे गच्छामः। महोदय, अतिनिद्रा अर्थं न योगे काले निद्रा चेत् अतिनिद्रा इति యాక్చువల్ అతినిద్ర అంటే ఎక్కువ నిద్రపోయేవాడు, దాన్ని ఏమంటారు? అతినిద్ర కాదా? దాన్ని అతినిద్ర అనాలి, అతినిద్రం అనకూడదు. ఓహో, అతినిద్రం ఇది అది అదే అతినిద్రం ఇత్యుక్తే నిద్రా సంప్రతి న యుజ్యతే, किन्तु अत्यधिका निद्रा इत्यस्मिन् अर्थे अतिनिद्रा इति शब्दः तद् अव्ययः न भवति। अव्ययं न भवति, अयं विशेषः अस्ति। भवतु, अग्रे गच्छामः। शब्दप्रकाशः, शब्दप्रादुर्भावः। शब्दप्रादुर्भावः इत्यस्मिन् अर्थे वर्तमानम् अव्ययं समर्थेन सुबन्तेन सस्यते इदं भवति। तर्हि इदानीं हरिशब्दस्य प्रकाशः, हरिशब्दस्य प्रकाशः नाम लोके सर्वत्रापि हरिः हरिः हरिः, हरिशब्दस्य लोके सर्वत्रापि प्रसिद्धिः इत्यर्थः।
नाम कदाचित् मनुष्यः तादृशं कार्यं करोति यदा तस्य मनुष्यस्य अपेक्षया मनुष्यस्य नाम्नः प्रसिद्धिः भवति। अवगतम्? मया पूर्वं दृष्टान्तः उक्तः खलु। यदा नृसिंहेन हिरण्यकशिपोः वधः कृतः तदानीं सर्वत्रापि हरिः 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 इति कश्चित् श्लोकः अस्ति, अहं स्मरामि। हरेर्हिरण्याक्ष पुरस्सरासुरः द्विपद्विषः प्रत्युतसा तिरस्क्रिया इत्यादि श्लोकः अस्ति कश्चित्। भवतु। हाँ, कौमुद्याम् इति हरि इति उदाहरणं दत्तं, किन्तु काशिकायाम् इति पाणिनि इति उदाहरणं वर्तते। इति पाणिनि इति उदाहरणं किमर्थम् अस्ति चेत् यदा पाणिनिना स्वकीया अष्टाध्यायी विरचिता तदानीं सम्पूर्णे लोके पाणिनि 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 इति प्रसिद्धिः जाता पाणिनि शब्दस्य। तर्हि इति पाणिनि। एवमेव हरिशब्दस्य प्रकाशः इति हरि। हरि ङस् इति इति अव्ययं शब्द प्रादुर्भावः इत्यस्मिन् अर्थे वर्तते। एकवारं इति हरि शब्दस्य उपयोगं करोति वा वाक्ये? प्लीज यूज इट इन अ सेंटेंस। इति हरि, हाउ इज इट यूज्ड? इति हरि साम्प्रतं लोके इति हरि वर्तते। साम्प्रतं लोके इति हरि वर्तते। That means हरि प्रसिद्धि है। साम्प्रतं लोके सर्वत्रापि हरिः हरिः इत्येव श्रूयते इत्यर्थः। अस्तु अस्तु, अवगतम्? भवतु। अद्यत्वे बहवः सन्ति खलु तादृशाः, तेषां विषये प्रयोक्तुं शक्यते भवद्भिः। क्रीडकाः सन्ति बहवः। भवतु अग्रे। अत्रापि प्रक्रिया पूर्ववत् इदानीं मया उक्तं खलु किम् इति चेत् अस्माभिः पूर्वपीठिका सम्यक् विरचिता। We have created the strong basement. Now we can run. इदानीं धावनं कर्तुं शक्यते। अत्र प्रक्रिया कापि विशिष्टा नास्ति, प्रक्रिया पूर्ववत् अस्ति। अग्रे गच्छामः। हाँ जी। विष्णोः पश्चात् अनुविष्णुः। विष्णोः पश्चात् अनुविष्णुः इति न भवति भोः, अनुविष्णु। अनुविष्णु इति भवति। अव्ययं खलु। विष्णोः पश्चात्। पश्चात् पश्चात् इत्युक्ते बिहाइंड, पीछे। तद् पीछे। तर्हि पीछे इत्यस्मिन् अर्थे वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। विष्णु ङस् अनु, विष्णोः पश्चात् समासः। सुब्लुक् प्रातिपदिक संज्ञा सुब्लुक्, अनन्तरम् अनु इत्यस्य उपसर्जन संज्ञा उपसर्जनं पूर्वं सु प्रत्ययः आगच्छति। सु इत्यस्य लुक् अव्ययादाप्सुपः इति सूत्रेण अनुविष्णु इति रूपम्। इदानीम् अत्र कौमुद्यां कश्चित् विशेषः वर्तते। कौमुद्याम् अत्रैव कश्चित् विशेषः उक्तः। भवन्तः सर्वेपि कौमुदीं पश्यन्ति वा? इदानीं कौमुदी अस्ति वा भवतां सकाशे? प्रेषितं खलु प्रथमदिने?
तत्र पश्यन्तु, तत्र पंक्तिः भवति पश्चात् शब्दस्य तु नायं समासः। इदानीं भवतां प्रश्नः स्यात्, सः प्रश्नः भवति चेत् तस्य प्रश्नस्य इदं समाधानं कौमुद्याम् उक्तम्। पश्चात् शब्दस्य तु नायं समासः, ततः पश्चात् स्रंस्यते ध्वंस्यते च इति भाष्य प्रयोगात् इति पंक्तिः कौमुद्याम् अस्ति। व्हाट इज द मीनिंग ऑफ द टेक्स्ट? तस्याः पंक्तेः आशयः कः चेत् आदौ प्रश्नः उद्भावनीयः। First, I have to raise the question in your minds. प्रश्नः आदौ उद्भावनीयः मया, तदनन्तरम् अर्थः ज्ञायते। इदानीं पश्यन्तु, पश्चात् इत्यस्मिन् अर्थे विद्यमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते इत्युक्तं खलु। तर्हि पश्चात् इत्यपि अव्ययम् अस्ति खलु। पश्चात् इति अव्ययम् अस्ति वा न वा? भोः, पश्चात् इति शब्दः अव्ययः खलु। तर्हि पश्चात् इति अव्ययं पश्चात् इत्यस्मिन् अर्थे अस्ति, तस्य समासः सुबन्तेन सह कुतो न भवति? किं प्रश्नः अवगतः? पश्चात् इत्यस्मिन् अर्थे विद्यमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते इत्युच्यते। तर्हि पश्चात् इत्यपि अव्ययम् अस्ति, और इदम् अपि अव्ययं पश्चात् इत्यस्मिन् अर्थे वर्तते। तर्हि अस्य समासः कुतो न भवति? न भवति, न भवति। भवन्तः चिन्तयेयुः हिंदी भाषायां तत्पश्चात् इति वदन्ति। हिंदी भाषायां किं वदन्ति? तत्पश्चात्, आफ्टर दैट, तत्पश्चात्। किन्तु हिंदी भाषायां यदुच्यते तद् पाणिनीय व्याकरण रीत्या असाधुः प्रयोगः। पाणिनीय व्याकरण रीत्या, हिंदी व्याकरण रीत्या भवतु नाम यत्किंचित्, किन्तु तत्पश्चात् इति प्रयोगः न करणीयः। किमर्थम् इति चेत् पश्चात् इति शब्दस्य तु नायं समासः इति पंक्तिः कौमुद्याम् अस्ति। पश्चात् शब्दस्य तु नायं समासः। किमर्थम् इति चेत् अष्टाध्याय्याः प्रथमाध्यायस्य प्रथमपादे सूत्रं वर्तते एकम्, अचः परस्मिन् पूर्वविधौ। अस्य सूत्रस्य यद् महाभाष्यं वर्तते पतंजलि मुनेः, यद् महाभाष्यं वर्तते, तस्मिन् महाभाष्ये कानि पुनरस्य योगस्य प्रयोजनानि? अस्य सूत्रस्य प्रयोजनानि कानि सन्ति इति प्रश्ने कृते भाष्यकारः वदति, स्तोष्याम्यहं पादिकमौदवाहिं ततः श्वोभूते शातनीं पातनीं च नेतरावागच्छतं धारणीं रावणीं च ततः पश्चात् स्रंस्यते ध्वंस्यते च। You don't think about shloka. Just we are getting the point here. That's all. Remain we have to leave. अस्माभिः श्लोकस्य चतुर्थी पंक्तिः द्रष्टव्या अस्ति। चतुर्थी पंक्तिः नाम अस्य सूत्रस्य प्रयोजनानि कानि इति प्रश्ने कृते भाष्यकारेण श्लोकरूपेण समाधानं दत्तम्। एतानि एतानि प्रयोजनानि सन्ति, एतानि एतानि रूपाणि सिद्ध्यन्ति इदं सूत्रं स्वीक्रियते चेत्। किं सूत्रम्? अचः परस्मिन् पूर्वविधौ इति सूत्रम्। तर्हि इदानीं
ततः पश्चात् स्रंस्यते ध्वंस्यते च इति प्रयोगः अस्ति भाष्यकाराणां। ततः पश्चात् इति भाष्यकारैः प्रयुक्तं न तु तत्पश्चात्। ततः पश्चात् इति भाष्यकारैः प्रयुक्तं न तु तत्पश्चात्। ततः इति पंचमी प्रतिरूपकम् अव्ययमस्ति। ततः इति पंचम्यन्तम् अव्ययं वर्तते। तर्हि ततः इति पंचम्यन्तं सुबन्तं तेन सह पश्चात् इत्यस्य समासः न कृतः भाष्यकारेण। अतः पश्चात् इति अव्ययं सदपि पश्चात् इति अव्ययं पश्चात् इत्यस्मिन् अर्थे अस्ति चेदपि पश्चात् शब्दस्य समासः न भवति सुबन्तेन सह। अवगतम्? अवगतं भोः? एतत् श्लोकरूपेण पश्चात् इति अव्ययं नास्ति इति। न न न नो नो श्लोकस्य तादृशं तात्पर्यं किमपि नास्ति, किन्तु तस्मिन् श्लोके भाष्यकारेण समासरहितः प्रयोगः कृतः। महोदय He has Bhashyakara has used non-compound word tatah paschat. That's all. तस्य श्लोकस्य तात्पर्यं पश्चात् शब्देन सह समासः न भवति इति नास्ति। अवगतम्? अवगतं वा? तर्हि ततः पश्चात् स्रंस्यते ध्वंस। तर्हि इदानीं भवतः प्रश्नस्य समाधानम् आगतम्। भवतां प्रश्नः कः आसीत्? पश्चात् इति अव्ययं यदस्ति तदपि पश्चात् इत्यस्मिन् अर्थे अस्ति खलु, अव्ययमपि अस्ति। तर्हि तस्य समासः सुबन्तेन सह किमर्थं न भवति इति चेत् प्रमाणभूतशब्दः पतञ्जलिः समासरहितं प्रयोगम् अकरोत्, अतः तत्प्रयोग सामर्थ्यात् अत्र समासः न भवति। पश्चात् शब्दस्य तु नायं समासः इति कौमुद्याम् उक्तम्। एतावता पुनरावलोकनं कुर्मः। आदितः विभक्ति इत्यस्य विभक्त्यर्थे उदाहरणम् अस्ति। विभक्त्यर्थे उदाहरणं वर्तते अधिहरि अधिगोपम्। भवन्तः अपि वदन्तु स्मृत्वा स्मृत्वा। समीपार्थे उदाहरणं वर्तते उपकृष्णम्। समृद्ध्यर्थे उदाहरणं वर्तते समृद्धिः सुमद्रम्। वृद्ध्यर्थे उदाहरणं वर्तते दुर्यवनम्। अर्थाभावे उदाहरणं वर्तते निर्मक्षिकम्। ఆచార్య సార్ ఒక అతినిద్రం ఉంది కదా సార్, ఇక్కడ ఏక విభక్తికి పూర్వ నిపాతే గోష్ఠ్యోర్ ఉపసర్జనస్య దాని రిలవెన్స్ నాకు అర్థం కాలేదు. ఏంటి ఏంటి మళ్ళీ అతిని అది ఒకసారి కెన్ యూ షో దట్ వన్స్ అగైన్. किम् अतिनिद्रम् इति वा? आम् पश्यामः पश्यामः। किमस्ति अत्र? निद्रा इत्यत्र इदानीं
Kriya Anedi, will it be a standard all for everyone? Everyone will just do the same way? अतिनिद्रं यथा भवान् एकं प्रक्रिया प्रदर्शितवान्, अन्यत्र तु डिफरेंट। एतत् स्त्रीलिङ्गमस्ति। न समीचीनः प्रश्नः। अन्य पुस्तकेषु इट इज कथम् अस्ति? स्टैंडर्ड फॉर्मेट न कस्मिन् भोः कस्मिन् पुस्तके नास्ति तद् वदतु। स्वाध्यायपीठम् अस्ति खलु, नोट्स् आई हैव सीन। Wanted to know, like, would it be different, or is there any gold standard? Like this is the way. యథాస్తి తథా. లేదంటే మీరు చెప్పింది ఏంటైతే స్టాండర్డ్ ఫార్మేట్ కాదన్నా, ఎందుకంటే అంటే స్టాండర్డ్ అని కాదు, అంటే వాళ్ళు తీసుకునే సెలెక్టివ్ గా ఇదానీం అస్మాభిः किं दृष्टम् इत्युक्ते विभक्त्यर्थे उदाहरणं अधिहरि एवं